येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। न जानामि कंप्यूटर मध्ये बहु समस्या दृश्यते ओपन एव न भवति किमपि अस्तु ओपन न भवति टेक्स्ट ओपन न भवति अस्तु यदा ओपन भवति पश्यामः वयम् आरम्भं कुर्मः वयं कदा कियत् पर्यन्तम् आगतवन्तः 50 खः एकनिमिषम् 50 खः पिस्ताच्च इति सूत्रं न पिस्ताच्च इति सूत्रं समाप्तम् अग्रिमं सूत्रं विंशतिकात् खः इति अग्रिमं सूत्रं विंशतिकात् खः अद्यर्थपूर्वात् द्विगोः इत्येव तत्रापि समानविषयः अनुवर्तते अध्यर्थविषयः विंशतिकात् खः इति द्विपदं सूत्रम् अध्यर्थपूर्वद्विगोः इति तत्र अनुवर्तते तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च तत्र विंशतिकात् खः इति खप् प्रत्यय विधायकं सूत्रम् अध्यर्थपूर्वकशब्दः प्रातिपदिकं द्विगुसंज्ञकप्रातिपदिकं तस्यैव विषयः अत्रापि अनुवर्तते तर्हि अध्यर्थशब्दपूर्वक तदा द्विगुसंज्ञक विंशति शब्दान्तप्रातिपदिकात् आर्हीयार्थे खप् प्रत्ययः भवति इति सूत्रस्य अर्थः सूत्रार्थः एवं भवति तत्र पूर्वसूत्रयोः तत्र उक्तमस्ति पश्यतु अध्यर्थपूर्वात् द्विगोरेव इत्येवेति पूर्वसूत्रयोः अध्यर्थपूर्वादित्यस्य द्विगोरित्यस्य प्रयोजन तत्र अध्यर्थविंशति अस्तु तत् त्यजतु इतः एव वदामि तर्हि अध्यर्थशब्दः अध्यर्थपूर्वकशब्दः अनन्तरं द्विगुसंज्ञकशब्दः एतेभ्यः खप् प्रत्ययः भवति इति तर्हि तत्र खप् प्रत्ययः भवति इति तत्र पुनः एवमस्ति तत्र एवम् अध्यर्थपूर्वद्विगोः लुक असंज्ञायाम् इति तत्र अस्ति परन्तु तत्तु अत्र न भवति कारणं यदि तत्र लुक् भवितव्यमस्ति पुनः एतस्य विधानस्य किमपि प्रयोजनमेव न भवति तेन कारणेन तत्तु अत्र नास्ति इति विधानसामर्थ्यात् अत्र लुक्लोपः न भवति विधानसामर्थ्यात् लुक्लोपः न भवति इत्याशयः अस्तु
तर्हि किं रूपं भवति तत्र कथमस्ति? विंशतिकीनाम् अध्यर्थविंशतिकीनाम् इति अध्यर्थविंशतिकीनम् इति तत्र उदाहरणम् अध्यर्थविंशतिकीनम् इति। तर्हि तत्र अध्यर्थविंशतिकीनम् इत्युक्ते किं वदामः सार्धैकविंशति इति सार्धैक कार्षापणविषये एव अस्ति तेन क्रीतम् इत्यर्थे अध्यर्थविंशतिकेन क्रीतम् इत्यर्थे अध्यर्थविंशतिकेन क्रीतम् इत्युक्ते किं वदामः यदा यदा अध्यर्थविंशति इत्युक्ते 30 एकविंशति एकं तदनन्तरं तस्य अर्धम् इत्युक्ते 10 आहत्य 30 इति। तर्हि अध्यर्थविंशति इत्युक्ते किं भवति 30 अध्यर्थविंशति इति 20 इति पूर्णं तस्य अर्धं 10 तद् अस्ति अधिकं तर्हि 30 इत्यर्थः। तर्हि 30 कार्षापणं वा भवतु 30 यत्किमपि अस्ति तत्र तेन क्रीतम् इत्यर्थे अध्यर्थविंशतिकेन क्रीतम् इत्यर्थे अध्यर्थविंशतिकशब्दात् खप् प्रत्ययः खप् प्रत्ययः भवति चेत् खप् प्रत्ययस्य ईनादेशः। तर्हि अध्यर्थविंशतिक ईन ईन यस्य चेत् अकारलोपः अध्यर्थविंशतिक ईन अध्यर्थविंशतिकीन इति तस्मात् सुप्रत्ययमादेशे पूर्वरूपे अध्यर्थविंशतिकीनम् इति। तदनन्तरम् अग्रिमम् उदाहरणं दिगु तस्य उदाहरणमपि तत्र दत्तमस्ति। दिगु इत्यस्य उदाहरणं द्विविंशतिकीनम् इति अस्ति। द्वौ च विंशति च इति द्विविंशतिक ख द्विविंशतिक ख द्विविंशतिक पुनः ईन द्विविंशतिकीनम् इति। कार्याईकन् इति अग्रिमं सूत्रं कार्याईकन् ईकन् इति प्रत्ययः ईकन् इति प्रत्ययः ईकन् इति प्रत्ययः भवति समानमेव अध्यर्थपूर्वद्विगोः इति अनुवर्तते तद्धिताः इति ज्ञाप्रातिपदिकात् इति प्रत्ययः परस्य इति सर्वं भवति। एवमेव खारी इति परिमाणवाचकशब्दः खारी इति एकः परिमाणवाचकशब्दः अध्यर्थकारिकम् इति। तर्हि खारी शब्दात् ईकन् इति प्रत्ययः भवति। ईकन् इति प्रत्यये किं भवति ईक इति तत्र भवति। ईकन् इत्यत्र ईक इति अवशिष्यते ईक नकारस्य लोपः अध्यर्थकारी अध्यर्थकारिकेन क्रीतम् इत्यर्थे अध्यर्थकारी ईकन् यस्य चेत् ईकारलोपे अध्यर्थकार ईक अध्यर्थकारीक तस्मात् सुप्रत्ययमादेशे पूर्वरूपे अध्यर्थकारीकम्। द्विगोः उदाहरणं द्विखारीकम् समानमस्ति तत्र किमपि वक्तव्यं द्वाभ्यां खारीभ्यां क्रीतम् इत्यर्थे द्वाभ्यां खारीभ्यां क्रीतम् इत्यर्थे
तत्र द्विखारीकम् इति उदाहरणं भवति। केवलखारी शब्दस्य अपि भवति इति वक्तुं वार्तिकम् आरब्धं। केवलायाश्च इति वक्तव्यम्। केवलखारी शब्दस्य इदानीम् अध्यर्थपूर्वखारी शब्दः उक्तः, दिगुमध्ये यः आगतः तस्य विषये उक्तः। इदानीं वार्तिककारः किं वदति? केवलायाश्च इति वक्तव्यम्। केवलायाश्च इति वक्तव्यम्। केवलायाश्च, केवलायाः कार्याः च ईगन् प्रत्ययः स्यात्। केवलायाश्च इति वक्तव्यम् इति। तर्हि किम्? एवं भवति, ईका भवति खारी, ईका भवति यस्येति च इति इकारलोपः, खार ईका भवति खारीका। मम एक श्रोत्रं कार्यं न करोति, तेन कारणेन बहु इम्बालेन्स् भवति, डिस्टर्बेन्स् भवति, कान्सन्ट्रेशन् कर्तुं न शक्नोमि। किमपि जलं गतमिव किमपि अस्ति। अस्तु, पणपादमाशशताद्यत्। पणपादमाशशताद् यत्। यत् प्रत्ययविधायकं सूत्रं। के शब्दाः? अनुवृत्ति अस्ति अध्यर्थपूर्वात् सर्व अध्यर्थपूर्वात् दिगोः इति अनुवर्तते। पण पाद माश शत इति शब्दद्वयं। पण पाद माश शत इति अध्यर्थ दिगु इति। अध्यर्थपूर्वादिति दिगोरिति च अनुवर्तते इत्यभिप्रेत्य उदाहरति। अर्थात् उदाहरणमेव साक्षात् उक्तम् इत्याशयः। तत्र उदाहरणादेव अस्माभिः ज्ञातव्यं तत्र अध्यर्थपण्यम् इति। द्विपण्यम्, अध्यर्थपाद्यं, द्विपाद्यम्। अध्यर्थपण्यम् इति उदाहरणं। किं भवति? अध्यर्थपणेन क्रीतम् इत्यर्थे। अध्यर्थपणेन क्रीतम् इत्यर्थे पणम् इति एते सर्वे परिमाणवाचकशब्दाः इति बेस्। तेन कारणेन एकैकत्र मया वक्तव्यं नास्ति। तत्र अध्यर्थपणम् इति, अध्यर्थपणेन क्रीतम् अध्यर्थपण्यम्। पुनः अन्यत् किं? द्वाभ्याम् इति पणाभ्यां क्रीतं द्विपण्यम्। यत् प्रत्ययः भवति चेत् प्रक्रिया भवन्तः जानन्ति। अध्यर्थपादम्, पादमित्यपि एकः परिमाणवाचकः। तत्रापि एवं कार्षापणमस्ति एकं। तत्र एतस्य परिमाणवाचकशब्दानां भवन्तः पश्यन्तु, तत्र कुत्रचित् प्राप्नोति एकैकस्य पाद इत्युक्ते किं परिमाणम्, आधुनिकपरिप्रेक्ष्ये किं भवति, एतस्य कियत् भवति इति सर्वं भवताम् असैन्मेण्ट् अस्ति, तत् सर्वं पश्यन्तु। इदानीं अहं विवरणं कर्तुं न पश्यामि। द्विपादम् इति अस्ति। द्विपादम् इति अग्रिमं किमस्ति? द्विपाद्यं। तदपि एकपरिमाणवाचकशब्दः। अध्यर्थपादेन क्रीतम् इति अध्यर्थपाद्यम्। एवं द्वाभ्यां पादाभ्यां क्रीतम् इति द्विपादम्। पादमित्यादिकम् इदानीन्तनकाले अपि अस्ति। पादमिति न वदति, पाव् इति वदति। पाव् इत्युक्ते पाद एव अस्ति खलु। पादः इति किमस्ति? एक किलो इत्युक्ते 4 पादाः। तर्हि एक पाव् इति भवन्तः वदन्ति। तस्य अर्थात् पाद इति पाव् इति भवति, तत्र किमपि नास्ति। अर्थस्य अर्थ इत्येव वदति। पादस्य किमर्थं पाद इति न वदति इति न जानामि। पादस्य कथं पाव् आगतम्? अर्थ एव वदति, अर्ध किलो इति एव वदति, अर्ध किलो इति एव वदति।
परन्तु पादकिलो इति न वदति, पाव् इति वदति। तर्हि अस्तु नाम इह पादः पत् इति न यस्य इति लोपस्य स्थानिवद्भावात् इति। तत्र किं नास्ति, तत्र यस्य इति च इति सूत्र इति लोपस्य स्थानिवद्भावात् इति, स्थानिवद् आदेशः इति अस्ति। तत्र लोपः तत्र किमस्ति, पादः पत् इति न भवति इति उक्तं। तत्र किमर्थं, तत्र यस्य इति च इति सूत्रस्य स्थानिवद्, कारणं तत्र द्विपाद इति शब्दः अस्ति खलु, द्विपाद। तर्हि पादशब्दस्य पत् इति न भवति। यस्य इति च इति अन्त्यवर्णस्य लोपः तस्य स्थानिवद्भावः भवति इति कृत्वा किं भवति, पादः पत् इति पदादेशः न भवति। तत्र पद्यत्यतदर्थे इति सूत्रेण पदादेशः तदपि न भवति। पदादेशस्य कृते सूत्रद्वयमस्ति, एकं तु पादः पत् इति सूत्रमस्ति, अपरं तु पद्यत्यतदर्थे इति अपि सूत्रमस्ति। तर्हि तत्र प्राण्यङ्गवाचिनाम् इति वयं पठितवन्तः पूर्वं, प्राण्यङ्गवाचिनां तत्र इति अस्ति, तदपि अत्र न भवति। एवं एतदेव भवति, अत्यपि न प्राण्यङ्गार्थस्यैव तत्र ग्रहणात् इति उक्तम्। अस्तु, एतत् सर्वं पूर्वतनविषयः। भवतः तानि सूत्राणि द्रष्टुं शक्नुते, यस्य इति च तु जानन्ति। पद्यत्यतदर्थे इति सूत्रम् एकवारं पश्यतु। अस्माभिः पठितम्, अहमेव पाठितवान् इति स्मरामि कुत्रचित्, समासप्रकरणे वा अथवा समासप्रकरणे वा तद्धितप्रकरणे वा, समासे अस्ति तत्। समासे अस्ति। अस्तु, शाणाद्वा इति अग्रिमं सूत्रं। शाणाद्वा किमस्ति तत्र, शाणाद्वा इति शाणशब्दः। शाणशब्दात् तत्रापि एवम् एतत् सर्वं समानं चलति। अध्यर्थ इति अनुवर्तते, अनन्तरं दिगोः इति अनुवर्तते, तत्तिथाः इति, एतत् सर्वं समानं भवति। शाणाद् विकल्पेन यत् प्रत्ययः विधीयते, पक्षे ठञ् प्रत्ययः। यत् प्रत्ययः भवति, पक्षे ठञ् प्रत्ययः भवति। पुनः अत्र लुक् भवति, पक्षे ठञ् भवति चेदपि तस्य लुक् लोपः भवति। तर्हि अध्यर्थशाणम् इति रूपद्वयं भवति। अध्यर्थपूर्वक दिगुपूर्वक शाणान्तशब्दात् किं भवति, अर्हीयेषु अर्थेषु विकल्पेन यत् स्यात् पक्षे ठञ्। समान अर्थः भो, किमपि न करणीयम्। अध्यर्थपूर्व दिगुपूर्वात् शाणशब्दात् किं भवति, एवं अर्हीयेषु अर्थेषु तद्भवति। शाणशब्दस्य लुक् तु पूर्वमेव उक्तमस्ति। तर्हि एकं यत् प्रत्ययः भवति, यत् प्रत्ययः तत्र भवत्येव। अध्यर्थशाणम् इति रूपम्, अध्यर्थशाणेन क्रीतम् इत्यर्थे अध्यर्थशब्दात्, अध्यर्थशाणशब्दात् यत् प्रत्ययः अध्यर्थशाण्यम् इति रूपं भवति। अनन्तरं ठञ् प्रत्ययः भवति चेत्, ठञ् प्रत्ययः भवति चेत् तत्र पूर्वोक्तशाणशब्दस्य लुक् लोपः भवति। लुक् लोपः भवति चेत् ठञ् प्रत्ययस्य लुक् लोपे सति अध्यर्थशाणम् इति रूपं भवति। एवमेवं द्विशाण्यम् अनन्तरं द्विशाणम् इत्यपि रूपमस्ति। तत्र उक्तं नास्ति, परन्तु भवति द्विशाण्यम् इति। द्वित्रिपूर्वात् अञ्च इति अग्रिमं सूत्रम्। द्वित्रिपूर्वात् अञ्च, द्वित्रिपूर्वात् अञ्च शाणात् इति अनुवर्तते। शाणादित्येव
चाद्यत् चकारग्रहणात् यत् प्रत्ययः द्वित्रिपूर्वात् अञ्च द्वित्रिपूर्वात् अञ्च तेन किं भवति रूपत्रयं भवति तदेव तत्र उक्तं तेन त्रैरूप्यम् इति उक्तं त्रिरूपता तर्हि किं किं भवति द्विशब्दात् त्रिशब्दात् परस्य शाणान्तप्रातिपदिकस्य आर्हीयेषु अर्थेषु किं भवति अण् प्रत्ययः स्यात् सूत्रे चकारग्रहणेन यत् प्रत्ययः अपि स्यात् वैकल्पिकमस्ति यत् प्रत्ययः विकल्पेन अस्ति यत् प्रत्ययः विकल्पेन अस्ति इति कृत्वा पक्षे औत्सर्गिकः ठञ् प्रत्ययः अपि भवति तर्हि अण् यत् वा अनन्तरं ठञ् तेन त्रैरूप्यम् इति उक्तम् अर्थात् त्रिप्रकारकं रूपं भवति इति उक्तम् तत्र प्रथममस्ति द्वैशाणम् इति अण् प्रत्ययः भवति चेत् आदिवृद्धिः भवति तत्र द्विशाण आदिवृद्धि द्वैशाण इति रूपं भवति द्वैशाणम् इति यत् प्रत्ययः भवति चेत् द्विशाण्यम् इति रूपं भवति ठञ् प्रत्ययः भवति चेत् लुकुलोपः भवति द्विशाणम् इति रूपं भवति तत्र पुनः त्रिशाणं त्रैशाणं त्रिशाण्यं त्रिशाणम् इत्यपि रूपं भवति तर्हि तत्र अण् प्रत्ययः भवति चेत् उत्तरपदवृद्धिः भवति वा इति प्रश्नः अस्ति परिमाणान्तस्य असंज्ञाशाणयोः इति सूत्रेण तत्र किं भवति नञ्यगर्भिततत्पुरुषः असंज्ञाशाणयोः इति तेन कारणेन तत्र किं भवति परिमाणान्तस्य असंज्ञाशाणयोः इति पर्युदासाद् आदिवृद्धिरेव तत्र किं भवति उत्तरपदवृद्धि न भवति इति आशयः आदिवृद्धि उत्तरपदवृद्धिविषयः नास्ति वस्तुतः तथापि तत्र एवं विवृतमस्ति पर्युदासाद् आदिवृद्धिरेव भवति आदिवृद्धिः भवति उत्तरपदवृद्धिः तु न भवति इति तस्य आशयः तत्र किमस्ति सप्ञा च असप्ञाशाणयोः इति अस्ति खलु सप्ञा च शाणं च सप्ञाशाणे न सप्ञाशाणे असप्ञशप्ञाशाणे इति तत्र शाणशब्दस्य उत्तरपदवृद्धिः न भवति तत्र शाणभिन्नस्य अपेक्षा यदि शाणशब्दस्य स्थाने अन्यशब्दः भवति चेत् तत्र उत्तरपदवृद्धिः भवति स्म शाणशब्दः अस्ति इति कृत्वा तत्र उत्तरपदवृद्धिः नास्ति इत्यर्थः अतः आदिवृद्धिः भवति आदिवृद्धिः भूत्वा द्वै इति रूपं भवति तदेव तत्र उक्तं परिमाणान्तस्य असंज्ञाशाणयोः इति पर्युदासाद् आदिवृद्धिरेव इति अत्र आदिवृद्धिरेव इति अवधारणशब्दः तेन किं उत्तरपदवृद्धिः नास्ति इति तस्य आशयः द्वैशाणं द्विशाण्यं द्विशाणम् इह इदानीम् अत्र किञ्चित् तत्र अग्रे इदानीं किञ्चित् विशिष्टं तत्र प्रतिपादयति तत्र इह ठञादयः त्रयोदश प्रत्ययाः प्रकृताः तेषां समर्थविभक्तयः अर्थाः च आकाङ्क्षिताः त इदानीम् उच्यन्ते इति अग्रे अग्रे किं प्रतिपादयति इति वदति तत्र इह इदानीम् एतस्य प्रकरणस्य आरम्भतः इदानीं पर्यन्तं त्रयोदश प्रत्ययानां विवरणं जातं त्रयोदश प्रत्ययानां निरूपणं कृतम् इदानीं पर्यन्तं परन्तु तस्य समर्थविभक्तयः तदनन्तरं तस्य अर्थः च विभक्तयः अपि वस्तुतः साकाङ्क्षमस्ति एकैकस्य अनुसारं भवति तदेव समर्थविभक्तयः अर्थाः आकाङ्क्षिताः आकाङ्क्षिताः इति तदा पूर्वमेवं प्रतिपादितं नास्ति तद् आकाङ्क्षितमस्ति साकाङ्क्षमस्ति तर्हि तस्य पुनः अग्रे इदानीं विवरणं करोति
तस्य अग्रे विवरणं क्रियते तदेव इदानीम् उच्यन्ते इति। पूर्वं किं किम् उक्तं? ठञ् अस्ति, ठक् अस्ति, पुनः ठन्, अनन्तरं यत्, कन्, डुन्, टिठन् इति एकमस्ति, टिठन्, अन्य, अण्ण, ख, ईकन्, यत्, तथा पुनः अण्ण। तत्र एवम् एते प्रत्ययाः अत्र प्रतिपादिताः। एतेषां विषये इदानीं किञ्चित् इतोपि विवरणं क्रियते। तत्र तेषाम् इदानीम् आकाङ्क्षिताः ते इदानीम् उच्यन्ते। तत्र किञ्चित् विभक्तिविषयकम् इत्यादिकम् अग्रे प्रतिपादयन्ति। वयं पश्यामः तत्र किं किं प्रतिपादयन्ति इति। यदा प्रतिपादनात् अवगन्तुं शक्यते तत्र विषयः कः इति। पश्यतु, इतः आरभते तेन क्रीतम् इति तत्र उच्यते एकम्। एतत् सूत्रं बहुवारम् अस्माभिः श्रुतं सूत्रम्। अत्र विभक्तिनिर्णयः भवति तेन तृतीयान्तेन इति तत्र अर्थः भवति। तत्र विभक्तीनाम् इदानीम् अर्थनिर्देशक पुरस्सरम् अग्रे प्रतिपादयति। तेन क्रीतम् इति तत्र प्रथमं सूत्रम्। पता नहीं, मुझे नहीं आया क्या? देखो उधर है क्या सामने? ठीक है, मम सखी अस्ति उपरितन। अद्य वार्तापत्रिका आगता वा न वा इति पृच्छति। सर्वप्रश्नानां मम समीपम् उत्तरमस्ति। अस्तु, अहं भीतः जातः, सत्यं वदामि। मम धारणा नासीत् एवम् आगच्छति। अस्तु, तेन क्रीतम् इति अस्ति। तेन क्रीतम् इत्यर्थे ठञ् प्रत्ययः भवति। तत्र अनुवृत्तितद्धिताः, कारण ठञ् अधिकारः चलति खलु, ठञ् अधिकारः चलति। तत्र तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः पुरश्च इति तदस्ति। तेन क्रीतम्। एतेन सूत्रेण पूर्वोक्त त्रयोदशानामपि प्रत्ययानां विषयेपि सत्यं तत्र एतदेव उच्यते। अर्थात् एतेन सूत्रेण तस्य एतस्य विवरणं करोति। तत्र क्रीतम् इत्यर्थे तृतीयान्त प्रातिपदिकात् क्रीतम् इत्यर्थे यथाविहित प्रत्ययाः स्युः इत्यर्थः। केवलं ठञ् इति नास्ति, एते सर्वे प्रत्ययाः भवन्ति। वस्तुतः एतत् सूत्रं पूर्वं वक्तव्यमस्ति। किमर्थम् अत्र उक्तं? तद् आचार्यस्य कोऽपि उद्देशः स्यात्। किमुक्तं? तत्र तेन क्रीतम् इत्यर्थे सामान्यसूत्रमस्ति। तेन क्रीतम् इत्यर्थे तेन क्रीतम् इति तेन शब्दप्रयोगेण अस्माभिः किं ज्ञातव्यं? तेन शब्दप्रयोगेण तृतीयान्तात् इति अवगन्तव्यं। तृतीयान्तात् इति अवगन्तव्यं। तेन इति अस्ति खलु, तस्य इति वदति षष्ठी, तत् इति वदति चेत् प्रथमा वा द्वितीया इति वयं जानीमः। तर्हि तृतीयान्तप्रातिपदिकात् क्रीतम् इत्यर्थे यथाविहितप्रत्ययाः भवन्ति इत्यर्थः। उदाहरणं तत्र एतत् पूर्वम् आगतं। गोपुच्छेन क्रीतं, गौपुच्छिकं, गोपुच्छेन क्रीतं। गोपुच्छेन इति गां दत्वा क्रीतम् इत्येव अर्थः। गोपुच्छं दत्वा तु क्रीतुं न शक्नोति। गोपुच्छं तु दातुं न शक्नोति। एवं तदेकः प्रयोगः गोपुच्छेन क्रीतः इति। गोः गावः पुच्छं स्वीकृत्य ददाति, तेन तथा न भवति, तथा नास्ति। गोपुच्छेन क्रीतम् इति तस्य आशयः तत्र एष एव अर्थः। गोपुच्छ शब्दात् ठञ् प्रत्ययः, ठक् प्रत्ययः न भवति, कारणम् एकत्र अगोपुच्छ इति अस्ति। वयं पूर्वं दृष्टवन्तः। अगोपुच्छ, गोपुच्छ भिन्न इतर इति। अत्र ठञ् प्रत्ययः भवति, ठक् न भवति। गोपुच्छ शब्दात् ठञ् प्रत्ययः औत्सर्गिकः ठञ्। गोपुच्छ ईक आदिवृद्धि, गौपुच्छ ईक यस्यति चेत् अकारलोपः, गौपुच्छिकम्। अन्य सर्वं तत्र वस्तुतः पूर्वम् आगतविषयः। सप्तधिकं, साप्तधिकं, सप्तत्या क्रीतम् इत्यर्थे सप्तति शब्दात् ठञ् प्रत्ययः। साप्तधिकम् इति रूपं भवति, आदिवृद्धि इकादेश। प्रास्थिकं तदपि आगतं पूर्वं। प्रस्थेन क्रीतम् इत्यर्थे वयं पूर्वं पठितवन्तः।
तत् केवलम् एतस्य सन्दर्भे उक्तम्। पुनः किमस्ति नैष्किकम् तदपि आगतं नैष्किकं निष्कशब्दः तत्र ठक् प्रत्ययः नैष्किकम् इति भवति। प्रास्तिकम् इत्यत्र ठञ् प्रत्ययः ठक् प्रत्ययस्य उदाहरणमस्ति नैष्किकं निष्कशब्द नैष्किकम् इति शब्दः अपि आगतः। अग्रिमं सूत्रम् इद्गोण्याः इति अग्रिमं सूत्रम् इद्गोण्याः इद्गोण्याः इत्त गोण्याः इति द्विपदं सूत्रम्। एतत् प्रथमाध्यायस्य द्वितीयपादस्य सूत्रमस्ति। प्रथमाध्यायस्य द्वितीयपादस्य सूत्रमस्ति। प्रसङ्गवशात् अत्र प्रासङ्गिकं सूत्रमत्र। तत्र गोण्याः इत्यस्य अतद्धितलुकि इति तत्र लिखितमस्ति। गोण्याः इत्यस्य अतद्धितलुकि तत्र लुक् लुक् अतद् लुक् तद् लुक् अत्यद्धितलुकि लुक् तद्धितलुकि इति सूत्रं तद्धितलुकि इति अनुवर्तते। लुक् तद्धितलुकि इति तदनुवर्तते। इत्यस्य किं भवति लुक् इत्यस्य तद्धितप्रत्ययस्य लुक् यत्र भवति तत्र गोणी शब्दस्य ह्रस्व इकारः आदेशः भवति इति। गोण्याः इत् स्यात् इति भवति तद्धितलुकि रैट्। गोण्याः इत् स्यात् तद्धितलुकि इति इत् स्यात् तद्धितलुकि इति तत्र इत् स्यात् तद्धितलुकि इति अहं किञ्चित् भिन्नम् उक्तवान्। इत् स्यात् तद्धितलुकि लुकः अपवादः एषः। गोणी शब्दः दीर्घः दीर्घ ईकारः अस्ति खलु ईकारः तस्य इकारादेशः भवति इति तत्र अस्ति। इकारादेशः भवति गोणी शब्दस्य इकारादेशः भवति। कुत्र इकारादेशः भवति? यत्र तद्धित प्रत्ययस्य लुक् लोपः भवति तत्र। तद्धित प्रत्ययस्य यत्र लुक् लोपः भवति गोणी शब्दात् परस्य तादृश गोणी शब्दस्य ह्रस्व इकार आदेशः भवति इति सूत्रार्थः। लुक् तद्धितलुकि इति आर्हीयस्य ठकः लुकि स्त्री प्रत्ययस्य इकारः इति तत्र एवमस्ति। पश्यामः उदाहरणेन स्पष्टं भवति। पञ्चगोणिः इति उदाहरणं। पञ्चगोणिः इति उदाहरणं। पञ्चभिः गोणीभिः क्रीतः पटः इत्यर्थे पञ्चगोणिः इति शब्दः। पञ्चभिः गोणीभिः क्रीतः इत्यर्थे पञ्चगोणि इति शब्दः। तत्र पञ्च